गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः
शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः
शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः
शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः लम्बोदराय देवानां नायकाय नमो नमः गणेशाय नमः शान्ताय विघ्नेशाय नमो नमः
लम्बोदराय देवानां नायकाय नमो नमः। गणेशाय नमः। शान्ताय विघ्नेशाय नमो नमः। लम्बोदराय देवानां नायकाय नमो नमः।